गीर्वाणैरध्यमानो दशमुखनिधनं कोसलेषु ऋष्यशृङ्गे पुत्रीयामिष्टिमिष्ट्वा ददुषि दशरथक्ष्माभृते पायसाग्र्यम् तद्भुक्त्या तत्पुरन्ध्रीष्वपि तिसृषु समम् जातगर्भासु जातो रामस्त्वम् लक्ष्मणेन स्वयमथ भरतेनापि शत्रुघ्ननाम्ना सर्वत्र गोविन्द राम सङ्कीर्तनम् गोविन्द गोविन्द कोदण्डी कौशिकस्य क्रतुवरमवितुम् लक्ष्मणेनानुयातो यातो भूस्तातवाच मुनिकथितमनो द्वन्द्वशान्ताध्वखेदः नृणाम् त्राणाय बाणै मुनिवचनबलात् ताटकाम् पाटयित्वा लब्ध्वा स्मादस्त्रजालम् मुनिवनमगमो देव सिद्धाश्रमाख्याम् मारीचम् द्रावयित्वा मखशिरसि शरैः अन्यरक्षांसि निघ्नन् कल्याम् कुर्वन्नहल्याम् पथि पदरजसा प्राप्य वैदेहगेहम् भिन्दानश्चान्द्रचूडम् धनुः अवनिसुताम् इन्दिरामेव लब्ध्वा राज्यम् प्रातिष्ठथास्त्वम् त्रिभिरपि च समम् भ्रातृवीरैः सदारैः आरुन्धानेरुशान्ध्रे भृगुकुलतिलके सङ्क्रमय्यस्व तेजो याते यातोऽस्य योध्याम् सुखमिह निवसन् कान्तया कान्तमूर्ते शत्रुघ्नेनैकदाथो गतवति भरते मातुलस्याधिवासम् तातारब्धोऽभिषेकः तव किल विहत केकयाधीशपुत्र्या तातोऽप्यायातु कामो वनम् अनुजवधू संयुतश्चापधारः पौराणारुध्य मार्गे गुहनिलयगत त्वम् जटाचीरधारी नावासन्तीर्य गङ्गाम् अधिपदविपुनस्तम् भरद्वाजमारात् नत्वा तद्वाक्यहेतो अतिसुखमवस चित्रकूटे गिरीन्द्रे श्रुत्वा पुत्रार्तिखिन्नम् खलु भरतमुखात् स्वर्गयातम् स्वतातम् तप्तो गत्वाम्बुतस्मै निदधिथ भरते पादुकाम् मेदिनीम् च अत्रिम् नत्वाथ गत्वा वनमतिविपुलम् दण्डकम् चण्डकायम् हत्वा दैत्यम् विराधम् सुगतिमकलय चारुघोषारभङ्गीम् नत्वागस्त्यम् समस्ताशरनिकर सपत्राकृतिम् तापसेभ्यः प्रत्यश्रौषी प्रियैषी तदनु च मुनिना वैष्णवे दिव्य चापे ब्रह्मास्त्रे चापि दत्ते पथि पितृसुहृदम् वीक्ष्य भूयो जटायुम् मोदाद्गोदातटान्ते परिरमसि पुरा पञ्चवट्याम् वधूत्या प्राप्तायाशूर्पणख्या मदनचलधृतेरर्थनैर्निःसहात्मा ताम् सौमित्रौ विसृज्य प्रबलतमरुषा तेन निर्लूननासाम् दृष्ट्वैनाम् रुष्टचित्तम् खरमभिपतितम् दूषणम् च त्रिमूर्धम् व्याहिंसीराशरानपि अयुतसमधिकान् तत्क्षणादक्षतोष्मा सोदर्या प्रोक्तवार्ता विवशदशमुखादिष्टमारीचमाया सारङ्गम् सारसाक्ष्या स्पृहितमनुगत प्रावधीर्बाणघातम् तन्माया क्रन्दनिध्यापित भवदनुजाम् रावणस्तामहर्षीत् तेनार्तोऽपि त्वमन्तः किमपि मुदमधा तद्वधोपायलाभात् भूय
मद्वधेनेति उक्त्वा याते जटायो दिवमथ सुहृद प्रातनो प्रेतकार्यम् गृह्णानम् तम् कबन्धम् जघनिथ शबरीम् प्रेक्ष्य पम्बातटे त्वम् सम्प्राप्तो वातसूनुम् भृशमुदितमना पाहि वातालयेश नीतः सुग्रीव मैत्रीम् तदनु हनुमता दुन्दुभे कायमुच्चैः क्षित्वाङ्गुष्ठेन भूयो लुलुविथ युगपत्पत्रिणा सप्तसालान् हत्वा सुग्रीव घातोद्यतमतुल बलम् बालिनम् व्याजवृत्या वर्षावेलामनैषीः विरहतरलितत्वम् मतङ्गाश्रमान्ते सुग्रीवेणानुजोक्त्या सभयमभियता व्यूहिताम् वाहिनीम् ताम् वृक्षाणाम् वीक्ष्य दीक्षु द्रुतमथ दयिता मार्गणा यावनम्राम् सन्देशम् चाङ्गुलीयम् पवनसुतकरे प्रादिशो मोदशाली मार्गे मार्गे ममार्गे कपिभिरपि तदा त्वत्प्रिया सप्रयासैः त्वद्वार्ता कर्णनोद्यत् गरुदुरुजवः सम्बाति सम्बाति वाक्य प्रोतीर्णार्मोऽधिस्रन्तत् नगरि जनकजाम् वीक्ष्य दत्त्वाङ्गुलीयम् प्रक्षुद्योद्यानमक्षक्षपणशणरण सोढबन्धोदशास्यम् दृष्ट्वा प्लुष्ट्वा च लङ्काम् झटिति स हनुमान्मौलिरत्नम् ददौ ते मनोजवम् मारुततुल्यवेगम् जितेन्द्रियम् बुद्धिमताम् वरिष्ठम् वातात्मजम् वानरयूथमुख्यम् श्रीरामदूतम् शिरसा नमामि त्वम् सुग्रीवाङ्गदादि प्रबलकपिचमु चक्रविक्रान्तभूमि चक्रोऽभिक्रम्यपारे जलधिनिशिचरेन्द्रानुजा श्रीयमाणः तत्प्रोक्ताम् शत्रुवार्ताम् रहसि निशमयन् प्रार्थना पार्थ्यरोष प्रास्ताग्नेयास्त्रतेजः त्रसदुदधिगिरा लब्धवान् मध्यमार्गम् कीशैराशान्तरोपाहृत गिरिनिकरैः सेतुमाधाप्य यातो यातून्यामर्द्यदंष्ट्रा नखशिखरिशिला सालशस्त्रैः स्वसैन्यैः व्याकुर्वन् सानुजस्त्वम् समरभुवि परम् विक्रमम् शक्रजेत्रा वेगानागास्त्रबद्ध पतगपतिगरुन्मारुतैर्मोचितो भूः सौमित्रिस्त्वत्र शक्ति प्रहृति गलदसोर्वातत् जानीत शैल घ्राणात् प्राणानुपेतो व्यकृणुत कुसृदि श्लाघिनम् मेघनादम् मायाक्षोभेषु वैभीषण वचनहृत स्तम्भन कुम्भकर्णम् सम्प्राप्तम् कम्बितो वीतलमखिल शमू भक्षिणम् व्यक्षिणोऽस्त्वम् गृह्णञ्जम्भारि सम्प्रेषित रथ कवचौ रावणेनाभियुध्यन् ब्रह्मास्त्रेणास्य भिन्दन् गलततिमबलाम् अग्नि शुद्धाम् प्रगृह्णन् देवश्रेणीव रोजीवित समरमृतैः अक्षतैर्ऋक्षसङ्घैः लङ्काभर्त्रा च साकम् निजनगरमगा सप्रिय पुष्पकेन प्रीतो दिव्याभिषेकैः अयुतसमधिकान् वत्सरान् पत्यरंसीः मैथिल्याम् पापवाच शिव शिव किलताम् गर्भिणीमभ्यहासीः शत्रुघ्नेनार्दयित्वा लवणनिशिचरम् प्रार्दयः शूद्रपाशम् तावद्वाल्मीकिगेहे
कृतवसति रूपासूत सीतासुतौ ते वाल्मीके त्वत्सुतोद्गापित मधुरकृते राज्ञया यज्ञवाटे सीतां त्वय्याप्तु कामे क्षितिमविशदसौ त्वं च कालार्थितो भूः हेतो सौमित्रिघाती स्वयमथ सरयू मग्न निःशेष भृत्यैः साकं नाकं प्रयातो निज पदमगमो देव वैकुण्ठमाद्यम् सोऽयं मत्यावतार तव खलु नियतम् मर्त्य शिक्षार्थिमेवम् विश्लेषार्थिर्निरागस्त्य जनपि भवेत् कामधर्माति सत्या नो चेत् स्वात्मानुभूतेः क्वनु तव मनसो विक्रिया चक्रपाणे सत्त्वं सत्त्वैकमूर्ते पवनपुरपते व्याधुनु व्याधितापान् जानकी कान्तस्मरणम् जय जय राम राम सर्वत्र गोविन्द नाम संकीर्तनम्।